ओं मुनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु ठञधिकारे आर्हीयप्रकरणे भवामः। ठञधिकारस्य आर्हीयप्रकरणस्य अस्य अस्माकं क्रमे दशमः पाठः गतपाठः प्रवृत्तः। अस्मिन् दशमे पाठे वयं सर्वादौ तत्र सूत्रं पठितवन्तः, तद्धरति वहत्या वहति भाराद्वंशादिभ्यः इति। तत्र भार इति शब्दात् परतः वंशादिगणे पठिताः ये शब्दाः सन्ति ते शब्दाः यदि भवन्ति, नैव वंशादिगणे पठितेभ्यः शब्देभ्यः परतः भारशब्दः यदा भवति तदा तेभ्यः तत्र यथाविहितं प्रत्ययः भवति। तत्र मूले उक्तमेव वंशादिभ्यः परो यः भारशब्दस्तदन्तं प्रातिपदिकं तत्प्रातिपदिकात् द्वितीयान्तादित्यर्थः इत्युक्तम्। तत्र वंशभारं हरति, वहति आवहति वा वांशभारिकः ऐक्षुभारिकः इति उदाहरणद्वयं साधितं। ततश्च भाराद्वंशादिभ्यः इत्यस्य तत्र व्याख्यान्तरमपि अस्माभिः दृष्टं। तत्र उक्तं यत् भारभूतेभ्यः वंशादिभ्यः इति अपि भाराद्वंशादिभ्यः इत्यस्य व्याख्यानम् अत्र क्रियते। तथा चेत् भारभूतान् वंशान् हरति इत्यस्मिन् अर्थे तत्र वांशिकः इति रूपं भवति। एवमेव आवहति, वहति, आवहति इत्यादिषु अर्थेषु अपि इमानि रूपाणि सिद्धानि भवन्ति। तदनन्तरं वसनद्रव्याभ्यां ठनकनम् इति तत्र सूत्रम् अस्माभिः पठितं। तत्र यथासङ्ख्यं ठन्कनौ वसन अपि च द्रव्य इति आभ्यां शब्दाभ्यां भवतः इति अपि अस्माभिः पठितं। तत्र वसनं हरति, वहति, आवहति वा वस्निकः अथवा द्रव्यकः इति रूपद्वयं तत्र अस्माभिः दृष्टं। वस्निकः इति ठनः पक्षे, द्रव्यकः इति कनः पक्षे। प्रकृते अपि तदेव तद्धरति वहत्या वहति इति अर्थस्य अनुवर्तनम् आसीत्। तदनन्तरं सम्भवत्यवहरति पचति इति सूत्रम् अस्माभिः पठितं। तत्र सम्भवति, अवहरति, पचति इति एतदर्थत्रये तत्र द्वितीयान्तात् यथाविहितं यथाविहितं प्रत्ययः भवति इति तस्य अर्थः दृष्टः। तत्र उदाहरणानि अस्माभिः साधितानि। तद्यथा प्रस्थं सम्भवति प्रास्थिकः कटाहः इति। तस्य अर्थः तत्र उक्तः, प्रस्थं स्वस्मिन् समावेशयति इत्यर्थः। तत्रैव तत्र स्त्रीलिङ्गे प्रास्थिकी ब्राह्मणी इति उदाहरणमपि तत्र दृष्टं। ततः प्रस्थम् अवहरति, उपसंहरति, पचति वा इति तस्य अन्येषु अपि अर्थेषु इदं रूपं प्रास्थिकमिति रूपम् अस्माभिः तत्र दृष्टं। प्रास्थिकं, प्रास्थिकी इति च। तत्र वार्तिकम् एकं पठितं, तत् पचति इति द्रोणादण च इति। तत्र चाठञ् अपि भवति, अण अपि च ठञ् इति प्रत्ययः भवति तत् पचति इत्यस्मिन् अर्थे। उदाहरणं तत्र साधितम् अस्माभिः, द्रोणं पचति द्रोणी इति। तत्र ठञः पक्षे रूपं साधितं, नैव अणः पक्षे रूपं साधितं। ठञः पक्षे तु द्रोणं पचति द्रोणीकी इति रूपान्तरम् अपि साधितं। ततश्च तत्र सूत्रम् अस्माभिः पठितम्, आढकाचितपात्रात् खोन्यदरस्याम् इति।
तत्र आढक अचित पात्र इति एतेभ्यां शब्दाभ्यां ख प्रत्ययः भवति, पक्षे ठिङ् भवति इति अर्थः दृष्टः। तत्र सम्भवत्यवहृति पचति इत्यस्मिन् अर्थे द्वितीयान्तात् प्रत्ययः भवति इति दृष्टं। तत्र आढकं सम्भवति, अवहरति, पचति वा आढकेन इति रूपं ख प्रत्ययपक्षे साधितम्। आढकिकी इति ठञ् पक्षे साधितम्। अचितशब्दात् ख पक्षे अचितीन, तत्र कनः पक्षे अचितिकी, नैव ठञः पक्षे अचितिकी इति रूपं साधितं। पुनः ख पक्षे पात्रीण पात्रशब्दात्, ठञः पक्षे तु पात्रिकी इति रूपं च साधितं। तदनन्तरं द्विगोष्ठंश्च इति सूत्रम् अस्माभिः पठितं। तत्र तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र द्विगुसंज्ञकात्, द्वितीयान्तात्, आढक इति शब्दात्, अचित इति शब्दात्, पात्र इति शब्दात् च, आढकान्तात् अचितान्तात् पात्रान्तात् च तत्र सम्भवत्यवहृति पचति इत्यस्मिन् अर्थे तत्र ठन् पक्षः, ठन् प्रत्ययः, ख प्रत्ययश्च भवति इति तत्र पठितं। द्विगोष्ठन् च ठन् अपि च ख, गतसूत्रात् ख इति च चकारेण प्रकृते गृह्यते इति तस्य अर्थः दृष्टः। तत्र मूले एव मूलकारेण उक्तं यत् आढकाचितपात्रात् इत्येव, नाम एभ्यः एव इदं भवति इति। ततश्च अग्रे उक्तम् आढकाद्यन्तात्, नाम सूत्रार्थः तस्य उक्तः आढकाद्यन्तात् द्विगोः सम्भवत्यवहृति पचति, अर्थात् सम्भवति इत्यादिषु अर्थेषु ष्ठन्खौ वा स्तः, नाम विकल्पेन ष्ठन्खौ भवतः। पक्षे ठञ् अपि भवति इति, तर्हि प्रत्ययत्रयम् अत्र भवति। एवं किल, नाम अत्र गतसूत्रात् ख इति स्वीकृतः, ततः अन्यतरस्याम् इत्यस्यापि अनुवर्तनं भवति इति बोध्यम्, अत एव एतादृशः अर्थः लभ्यते इति अस्माभिः ह्यः गतपाठे पठितं सर्वमपि। तदनन्तरं तत्र ततः अग्रे या पङ्क्तिः, तत्र तस्य अध्यर्थिति लुक्, नाम ठञः पक्षे लुकेशः उच्यमानः वर्तते, षित्वात् ङीष् भवति। तत्र एकं रूपम् अस्माभिः साधितमासीत्। तत्र द्व्याढकिकी इति रूपं साधितमासीत्। द्व्याढकिकी इति रूपं ष्ठनः पक्षे साधितं। तत्र द्व्याढके सम्भवति, अवहरति, पचति इति इत्यादिषु अर्थेषु द्व्याढक इति द्वितीयान्तात् द्विगोष्ठञ्च इत्यनेन ष्ठन् प्रत्ययः, ख प्रत्ययश्च भवति। तत्र ष्ठनः ठ अवशिष्यते, तस्य इकादेशः द्व्याढ इक भत्वात् अलोपः, द्व्याढ इक द्व्याढिक, तत्र ठन् षित् वर्तते, अतः ततः पूर्वमुक्तमेव पश्यन्तु, षित्वात् ङीष् इति। तर्हि द्व्याढ इ, ढकारोत्तरवर्ती यः अकारः तस्य लोपः भवति, द्व्याढ इ, क्षन्तव्यः, द्व्याढक इ, ककारोत्तरवर्तिनः अकारस्य लोपः भवति, द्व्याढक इ, क्षन्तव्यः, द्व्याढकिक इति खलु मूलतः शब्दः साधितः, तस्मात् ङीष् द्व्याढकिक इ, तदनन्तरं यस्य च इत्यनेन अकारलोपः, द्व्याढकिक इ, द्व्याढकिकी इति रूपं सिद्धं भवति। सुप्रत्ययः तस्य हलङ्यादिना लोपे सति द्व्याढकिकी इति रूपं सिद्धं भवति इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च दशमः पाठः आर्हीयप्रकरणस्य सम्पन्नः। अधुना तावत् तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य एकादशः पाठः अग्रे भवति आरब्धः। अस्मिन् एकादशे पाठे वयम् अग्रे उदाहरणमनुसरामः।
गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थमासीत् पश्यन्तु। द्व्याढकिकीति द्वे आढके सम्भवत्यवहृति पचति वेत्यर्थे तद्धितार्थ इति दिगुहुष्ठन् षित्वादङीषित्यर्थः। अयञ्च विषयः अस्माभिः अत्र स्मृतः अपि। अग्रे कथयिष्यति विशिष्टं विचारं। ततः तद् किं कथयन् अस्ति इति पश्यामः अग्रे। अत्र नैवाभ्याम् इति ऐ चिह्न। नैवाभ्यां पदान्ताभ्यां पूर्वोदताभ्यामयि च इति सूत्रं पूर्वम् अस्माभिः पठितं वर्तते। तर्हि तेन सूत्रेण ऐजागमः स्यात् द्व्याढकिकी इति न, परन्तु तत्र द्वय्याढकिकी इति स्यात्। यथा वैयाकरणी इति भवति तद्वत् ऐजागमे सति इति चेत् तथा न, तथा तु अत्र न शङ्कनीयम्। कुतः कथयति? वृद्धिनिषेधसन्नियोगशिष्टत्वात्। नाम वृद्धिनिषेधः, वृद्धिः यत्र आदिवृद्धिः यत्र प्राप्यमाणा वर्तते तत्रैव ऐजागमः भवति इति पूर्वमस्माभिः उक्तमेव। आदिवृद्धिं प्रबाध्य अयम् ऐजागमो भवति। कथयति? वृद्धिनिषेधसन्नियोगशिष्टत्वात् णित् किदभावेन, नाम परतः ष्ठन् ङित् नास्ति, णित् नास्ति, किद् नास्ति, वृद्धेरप्रसक्तेः, नाम वृद्धिरेव अत्र न प्रवर्तते। अस्य ऐजागमस्य प्रसङ्गः अथवा प्रवृत्तिः तत्र एव यत्र वृद्धिः प्राप्यमाणा भवति। यत्र तु वृद्धिः प्राप्यमाणा न भवति तत्र तु ऐजागमः अपि न भवति। समीचीनं। ततश्च तत्र अग्रे कथयति। मूले पश्यन्तु, उदाहरणम् अपरं किं दत्तं? द्व्याढकीना खप्रत्ययपक्षे इदम् उदाहरणं वर्तते। तत्र कथयति खे रूपं। तर्हि विग्रहः अत्रापि द्व्याढके सम्भवत्यवहृति पचति। सम्यक्। द्व्याढके सम्भवति तस्य च अर्थः नाम स्वस्मिन् समावेशयति इति यथा पूर्वमर्थाः दृष्टाः तद्वदेव अत्रापि अर्थाः द्रष्टव्याः। सम्भवति अवहरति, अवहरति नाम अपसारयति अथवा लुण्ठति, पचति, अस्य च अर्थः अस्माभिः ज्ञायते एव। समीचीनम्। आम्, तर्हि प्रकृते तत्र द्व्याढक इत्यस्मात् शब्दात् ख प्रत्ययः, तस्य ईनादेशः। द्व्याढक ईन, द्व्याढकीन, तत्र टाप् भवति, अदन्तत्वात् द्व्याढकीना इति रूपं सिद्धं भवति। अग्रे कथयति द्विगोः इति द्व्याढकी। तत्र व्याख्याता कथयति ठञ् अध्यर्थ इति तस्य लुक्। द्वे द्व्याढके सम्भवत्यवहृति पचति इत्यस्मिन् अर्थे तत्र औत्सर्गिकः ठञ् तस्य अध्यर्थपूर्वद्वयोर्लुगसंज्ञायाम् इत्यनेन सूत्रेण लुग् भवति। किमवशिष्यते? द्व्याढक इत्येव। तदनन्तरं द्विगोः इति ङीप् इत्यर्थः। ततः द्विगोः इत्यनेन ङीप् प्रत्ययः भवति। तत्र द्व्याढक इ, द्व्याढक इत्यत्र ककारोत्तरवर्ती यः अकारः तस्य लोपः भवति। द्व्याढक इ, द्व्याढकी, सुप्रत्ययः संज्ञायनसोर्लोपे सति द्व्याढकी इति रूपं सिद्धं भवति। सम्यक्। अग्रे कथयति प्रत्ययलक्षणमाश्रित्य ठयन्तलक्षणङीप् न इति अपरिमाणविस्ताच्चितकम्बलेभ्यो न तद्धिलुगि इत्यत्र उक्तम्। समीचीनं। भवन्तः स्मरेयुः स्त्रीप्रत्ययप्रकरणे तत्र
अपरिमाणविस्ताच्चितकम्बलेभ्यो न तद्धितृहि इत्यत्र अस्माभिः व्याख्यायां पठितमासीत्, प्रतिपादितमासीत्। तत्र किं यदि नाम तादृशात् प्रत्ययादेव टिड्ढाणयन्द्वयसजित्यनेन प्रत्ययः भवति यस्य प्रत्ययस्य सकाशात् लब्धः अकारः अथवा प्रत्ययांशः तत्र शब्दस्य अन्ते भवेत्। एवं खलु प्रकृते तु द्व्याढक इत्यत्र तु ठञ् यः अस्ति सः तु लुप्तः, सः तु अत्र नास्ति। द्व्याढक इत्यत्र अन्ते विद्यमानः अकारः ठञः अवयवः नास्ति। ठञः अवयवः नास्ति इति कृत्वा अत्र ठयन्तलक्षणं ङीपि न प्रवर्तते। अतः तत्र द्विगोः इति आरभ्यते। द्विगोः इत्यनेन ङीपत्र उच्यते। कथयति इति अपरिमाणविस्तित्यत्र उक्तं। तत्र भवन्तः यदि गत्वा पुनः पश्यन्ति तर्हि विस्तरेण व्याख्यात्र तत्र चर्चा कृता अस्ति। अस्माभिश्च तत्र विस्तरेण अयं विचारः विचारितः। समीचीनम्। ततः अग्रे कथयति अध्यर्दिक् इति लुक् ठञः एव, न तु ठन् खयोरपि। अध्यर्दलुकुपूर्वलुकुसंज्ञायाम् इत्यनेन ठञः एव लुक् क्रियते। ठन् अपि च ख इति यौ प्रत्ययौ अस्माभिः द्व्याढकिकी द्व्याढकीना इत्यत्र विहितौ तयोः न भवति। कुतः? विधिसामर्थ्यात्, विधानसामर्थ्यात्। यदि तयोः अपि लुक् स्यात् तर्हि अनयोः विधानमेव व्यर्थं स्यात्। प्रकृते विधानमेव व्यर्थं स्यात्। विधानवैयर्थ्यात् इदमुच्यते यत् प्रकृते अनयोः लोपः न भवति। ठञ् तु यः विहितः सः अत्र एतदर्थमेव न विहितः, तस्य तु अन्यत्रापि उत्सर्गस्थलेषु प्रयोजनं वर्तते एव। अतः तस्य तु अध्यर्थपूर्वलुकुसंज्ञायाम् इत्यनेन लुक् भवितुम् अर्हत्येव। सम्यक् इति तत्र आढकान्तात् द्विगोः ष्ठनः खस्य ष्ठयः च उदाहरणानि अस्माभिः दृष्टानि। समीचीनम्। ततः अग्रे कथयति द्व्याचितिकी द्व्याचितिनेति कथयति ष्ठनि खेचरूपम् उपरि पश्यन्तु। द्व्याचितिकी कथं विग्रहः? द्व्याचिते सम्भवत्यवहरति पचति इति। द्वितीयान्तात् ष्ठनि सति द्व्याचित ठ द्व्याचित इक द्व्याचित् इक द्व्याचितिका ततः षित्वात् ङीष् द्व्याचितिक् इ द्व्याचितिकिक इ द्व्याचितिक् नैव द्व्याचितिकी द्व्याचितिक इ ठञ् ष्ठनः अनन्तरं द्व्याचितिका इति खलु स्थितिः लब्धा। तकारोत्तरवर्ती यः अकारः तस्य लोपः जातः। द्व्याचित् इक द्व्याचितिका इति मूलशब्दः सिद्धः। ततः तत्र षित्वात् ङीष् द्व्याचितिका इ ककारोत्तरवर्तिनः अकारस्य लोपः। द्व्याचितिकी सुप्रत्ययः तस्य लुक्। द्व्याचितिकी इति रूपं सिद्धं भवति। एवं किल खेच द्व्याचितीना इति रूपं सिद्धं भवति। यथा साक्षात् तथा यथा द्व्याढकीना इति साधितं। द्व्याचिते सम्भवत्यपहरति पचति इति विग्रहे
तत्र इदं रूपं सिद्धं भवति। ख इत्यस्य ईनादेशः अन्यच्च पूर्ववत् कार्यम् अत्र ज्ञातव्यम्। समीचीनम्। अग्रे कथयति अथ द्व्याचितशब्दात् ठञो लुकि किल द्व्याचिते सम्भवत्यवहृति पचति इति ठञ् अपि भवति खलु पक्षे इत्युक्तम्। अतः ठञः लुकि केन तत्र अध्यर्थपूर्वद्विगोर्लुकसंज्ञायां कथयति द्विगोः इति ङीपमाशङ्क्याः अपरिमाणेति ङीपनिषेधादिति मूले पश्यन्तु अपरिमाण तदेव अपरिमाणविस्ताचितकम्बल्येभ्यो न दध्यतृकी इति ङीपनिषेधात् तच्च सूत्रं स्त्रीप्रत्ययप्रकरणे अस्माभिः पठितम्। इति ङेपनिषेधः द्व्याचिता इति नाम प्रकृते ङीप् न भवति परन्तु टाबेव भवति। प्रकृते द्विगोः निषेधः अयं वर्तते कः अपरिमाणविस्ताचितकम्बल्येभ्यो न दध्यतृकी एवं खलु। अतः प्रकृते अपि तस्य प्रवृत्त्या ङीप् न भवति ङीप् निषिद्धो भवति टाप एव प्रसक्तिः भवति इति भावः। समीचीनम्। ततः अग्रिमं रूपं वर्तते। इदानीं तत्र अचितान्तात् द्विगोः अपि त्रीणि उदाहरणानि दृष्टानि। द्व्याचितिकी द्व्याचितीना द्व्याचिता। इदानीम् अन्तिमशब्दः सूत्रे वर्तते नाम तत्र अनुवृत्त्या यः लब्धः कः पात्र इति। तर्हि तत्र विग्रहः द्विपात्रे सम्भवत्यवहृति पचति। तत्र ष्ठनः पक्षे द्विपात्रिकी इति रूपं भवति। यथा पूर्वं प्राक्तने उदाहरणे ष्ठनः पक्षे साधिते तद्वत् प्रकृते अपि सम्यक्। ख प्रत्यये पक्षे द्विपात्रीणा ख स्थाने ईनादेशः टाप् भवति। णत्वम् अत्र विशेषः भवति। एवं खलु। तर्हि तत्र द्विपात्रीणा इति रूपं सिद्धं भवति। ततः ष्ठञः पक्षे द्विपात्रे सम्भवत्यवहृति पचति इति औत्सर्गिकः ष्ठञ् भवति। नाम विकल्पेन एतेन सूत्रेण एव विकल्पे औत्सर्गिकः ष्ठञ् भवति। तस्य च ष्ठञ् ठञ् चाट् पक्षे ठञ् इत्युक्तं खलु। अतः तस्य च अध्यर्थपूर्वद्विगोर्लुकसंज्ञायाम् इत्यनेन लुक् भवति। एवं खलु। द्विगोः इति ङीप् भवति द्विपात्री इति रूपं तत्र सिद्धं भवति। एवं किल। ततः एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् इतः अग्रे अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवं। कथमिति चेत् कुलिजाल्लुक्खौ च सूत्रे प्रथमं पदं भवति कुलिजात्। कुलिज इति शब्दस्य पञ्चमी विभक्तेः एकवचनान्तम् इदं रूपं भवति। ततः द्वितीयं पदं भवति लुक्खौ इति। लुक् च खश्च लुक्खौ प्रथमान्तम् इदं पदं भवति। प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति। ततः च इति तृतीयं पदम् अव्ययपदं सूत्रे भवति। सम्यक्। तत्र प्रकृतसूत्रं प्रति
द्विगोष्ठंश्च इत्यस्मात् सूत्रात् द्विगोः इत्यनुवर्तते। सम्भवत्यपहृति पचति इति अनुवर्तते। तद्धर्ति वहत्यावहतिपहाराद् वंशादिभ्यः इत्यस्मात् तद् इति द्वितीयान्तम् अनुवर्तते। औत्सर्गिकः ठञ् तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा एते च अधिकाराः अत्र अनुवर्तन्ते। व्याख्याता कथयति अन्यतरस्याम् इत्यनुवृत्तिम् अभिप्रेत्याह आम् यथा गतसूत्रे अन्यतरस्याम् इत्यस्य अनुवृत्तिः अनुवर्तनं भवति। कुतः आढकाचितपात्रात् खोऽन्यतरस्यां तद्वत् प्रकृतसूत्रे अपि अन्यतरस्याम् इत्यस्य अनुवर्तनं भवति इति भावः। समीचीनं। ततः प्रकृते तत्र अग्रे कथयति व्याख्याता लुक्खौ वास्त इति मूले पश्यन्तु। कुलिजान्ताद्विगोः सम्भवत्यादिषु अर्थेषु लुक्खौ वा स्तः चाष्ठंश्च तत्र व्याख्याता कथयति आर्हात् इत्यत्र परिमाणपर्युदासात् ठगभावे प्राग्वहतीयस्य ठयः अध्यर्थ इति नित्यं लुकि प्राप्ते लुको विकल्पविधिः। नाम ठक् तु अत्र न भवति यतः पर्युदासः निषेधः तत्र उक्तः वर्तते। एवं खलु। परन्तु ठयः अपि अत्र अध्यर्थपूर्वदिगोर्लुकसंज्ञायाम् इत्यनेन नित्यलुक् प्राप्तः। परन्तु सः लुक् अत्र विकल्प्यते इति भावः। अग्रे कथयति चात्ष्ठंश्च नाम चकारग्रहणसामर्थ्यात् ष्ठन् इत्यपि प्रत्ययो भवति इति। तदेव यथा गतसूत्रे साक्षात् तथैव कथयति तथा च ठञो लुक् खश्च ष्ठंश्च इति तृतीयं विकल्प्यते। ठयः लुक् भवति ख प्रत्ययोऽपि भवति ष्ठन् प्रत्ययोऽपि भवति। एवं खलु। लुक् तु ठयः एव। कथयति तत्र ष्ठनः खस्य ठयो लुकश्च अभावे ष्ठनः तत्र ष्ठन् प्रत्ययः वर्तते ख च यः वर्तते ठञ् च यः वर्तते लुकश्च अभावे नाम लुकः च अभावे ठयः श्रवणं पर्यवस्यति नाम ठयः श्रवणं भवत्येव इति। तदाह लुगभावे ठयः श्रवणं नाम यस्मिन् पक्षे लुग् न भवति तस्मिन् पक्षे ठञ् श्रूयते इति भावः। सम्यक् उदाह्रियते। प्रथमम् उदाहरणं द्विकुलिजी इति कथयति ठयः लुकिरूपम्। एवं खलु। तत्र द्विकुलिजे सम्भवत्यवहृति पचति इत्येवं रीत्या विग्रहः उच्यते। तर्हि द्विकुलिज इति द्वितीयान्तात् तत्र कुलिशब्दः परिमाणवाचकः वर्तते। विशेषः अर्थः तु कोशे द्रष्टव्यः। आं तर्हि तत्र ठञ् भवति। ठयः अध्यर्थपूर्वदिगोर्लुकसंज्ञायाम् इत्यनेन लुक् द्विगोः इत्यनेन ङीप् भवति। अतः तत्र द्विकुलिज इत्यस्मात् ङीप् द्विकुलिज इ यस्य इत्यनेन अकारलोपः द्विकुलिज् इ द्विकुलिजी सुप्रत्ययः हर्म्यादिनाथस्य लोपः द्विकुलिजी इति रूपं सिद्धं भवति। खप्रत्ययपक्षे कथयति व्याख्याता द्विकुलिजीना मूले पश्यन्तु। द्विकुलिजीना कथयति खे रूपं नाम खप्रत्ययपक्षे इदं रूपं भवति। तदेव विग्रहः तथैव सर्वत्रापि द्विकुलिजे सम्भवत्यवहृति पचति। अतः द्विकुलिज ख द्विकुलिज ईन अकारलोपः द्विकुलिजीन अदन्तत्वाट्टापि सति द्विकुलिजीना इति रूपं सिद्धं भवति। ततः
द्विकुलिजिकी कथयति ष्ठनि रूपं नाम यस्मिन् पक्षे ष्ठनः लोपः न भवति। यथा लुक् अपि अत्र विकल्प्यते किल इत्युक्तम्। अतः द्विकुलिजिकी नैव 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 ष्ठनः पक्षे तु सत्यं लुग अभावपक्षे इमानि सर्वाणि रूपाणि खलु दृश्यमानानि वर्तन्ते। आम्, ष्ठनपक्षे आदिवृद्धिर्न भविष्यति। ठस्य इकादेशः अकारलोपः द्विकुलिजक् द्विकुलिज् इका द्विकुलिजिका षित्वात् ङीषि सति द्विकुलिजिकी इति रूपं सिद्धं भवति। समीचीनं। ततः द्वैकुलिजिकीति कथयति ठञो लुगभावे रूपम् इति। नाम ठञः यस्मिन् पक्षे लुक् न भवति तस्मिन् पक्षे इदं रूपं भवति। द्वै तत्र ठञ् ङित् वर्तते, अतः ङित्वात् आदिवृद्धिः तत्र भवति। सम्यक्। अतः द्वै कुलिजिकी इति रूपं तत्र सिद्धं भवति। एवं किल। ततः अग्रे उच्यते तत्र द्वै कुलिजिकी इत्यत्र ऐजागमः न शङ्क्यः। यथा पूर्वमपि शङ्का कृता खलु क्व द्व्याढकी इत्यत्र। अत्र तु द्वि इति तत्र पदान्तत्वं नास्ति, अतः पदान्ताभ्यां पूर्वताभ्याम् ऐचित्यस्य प्रवृत्तिरेव तत्र नास्ति। वृद्धिस्तु भवति, आदिवृद्धिस्तु भवति, तत्र क्लेशो नास्ति। सम्यक्। अग्रे कथयति परिमाणान्तस्य इत्यस्य असंज्ञाषाणकुलिजानाम् इत्युक्तेर्नोत्रवृद्धिः परिमाणान्तस्य संज्ञाषाणयोः इति खलु उक्तम्। तर्हि तत्र किमुक्तम्? असंज्ञाषाणकुलिजानाम् इत्युक्तेर्न दोषः। तत्र पूर्वमुक्तं वार्तिकत्वेन उक्तं वा केन उक्तं? परिमाणान्तस्य इत्यत्र असंज्ञाषाणकुलिजानां प्रायः तत्र महाभाष्ये उक्तम् इति भाति। वनवः परिमाणान्तस्य संज्ञाषाणयोः इत्यत्र इदं वचनं महाभाष्ये उक्तम् इति चिन्तनीयं। यतः पूर्वम् अस्माभिः तत्र परिमाणान्तस्य संज्ञाषाणयोः इत्यत्र तु उत्तरवृद्धिः स्यात् ङिदादौ परमनैष्किकः इत्याद्युक्तम्। परन्तु एतत् प्रायः भाष्ये उक्तम् इति चिन्तयामि। असंज्ञाषाणकुलिजानाम् इत्युक्तेर्नोत्तरपदवृद्धिः इदं वार्तिकत्वेन उक्तं स्यात् इति भाति। विशेषस्तु भाष्ये द्रष्टव्यः। अस्तु, तर्हि एतावान् विशेषः तत्र कुलिजाल्लुक्खौ च इति सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते एवं सोऽस्यांशवसनभृतयः एवं। तत्र प्रथमं पदं भवति सः इति। तच्छब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम् इदं भवति। समीचीनं। ततः कथयति नैव अग्रिमं पदम् अस्ति सूत्रे अस्य इति षष्ठ्यन्तं पदं वर्तते। सः अस्य अंशवसनभृतयः इति तृतीयं पदं भवति। प्रथमान्तमिदं पदं भवति, प्रथमाविभक्तेः बहुवचनान्तमिदं पदं भवति। तत्र अंशश्च
वस्नञ्च भृतिश्च अंशवसनभृतयः एवं रीत्या इतरेतरयोगद्वन्द्वः अवगन्तव्यः। प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात्वा इति अनुवर्तते। औत्सर्गिकप्रत्ययविधिः अपि अत्र प्रकरणानुरोधेन ज्ञेयः। व्याख्याता कथयति स इति प्रत्येकम् अंशादिष्वन्वेति। सः इति अस्ति खलु, सः अस्य अंशः, सः अस्य वस्नं, सः अस्य भृतयः इत्यत्र अन्वेति, तदेव कथयति। सः अस्य अंशः, व्याख्यातारं पश्यन्तु। आम्, वस्नमिति नपुंसकलिङ्गे, अतः नपुंसकलिङ्गे विग्रहः वक्तव्यः। तद् अस्य वस्नं, सास्य भृतिः, सा अस्य भृतिः इत्यर्थेषु प्रथमान्तात् यथाविहितं प्रत्ययाः स्युरित्यर्थः। प्रथमान्तात् यथाविहितम् अत्र प्रत्ययाः भवन्ति। अर्थाः त्रयः उक्ताः एव। सः अस्य अंशः, तत् अस्य वस्नं, तत् सा अस्य भृतिः इत्येवं रीत्या। एवं किल। तर्हि क्रमशः उदाहरणानि द्रष्टव्यानि, यानि मूले दत्तानि। कथयति अंशो भागः, अर्थं कथयन्नस्ति आदौ। अंशो भागः अग्रे कथयति। वस्नं मूल्यम् अग्रे कथयति। तत्र भृतिर्वेतनं, मम पुस्तके भूतिर्वेतनमिति जातमस्ति, तत् सम्यक् कर्तव्यं। तत्र भूति इति न भृति इति वर्तते। भृतिर्वेतनम् अर्थान् उक्त्वा युगपत् अग्रे एकेन वाक्येन उदाहरणं प्रस्तौति। किं कथयति पश्यन्तु। एकेन वाक्येन सर्वाणि उदाहरणानि प्रस्तौति ग्रन्थकारः। किं कथयति पश्यन्तु। पञ्च अंशः वस्नं भृतिर्वा अस्य पञ्चकः इति। पञ्च अंशः अस्य, पञ्चवस्नम् अस्य, पञ्च भृतिः अस्य, एवं खलु। सः कः पञ्चकः इति। पञ्च इत्यनेन तत्र समुदायः ग्राह्यः, अतः अंशः भृतिः, अंशः वस्नं भृतिः इत्यत्र एकवचनस्य सङ्गतिः भवति। सम्यक्। पञ्चभागः अस्य इत्यर्थः, अथवा पञ्चवस्नम् अस्य, वस्नं नाम पूर्वमुक्तमस्ति, मूल्यम् अस्य। पञ्च इति एतावत् वस्नम् अस्य वर्तते, अथवा पञ्च इत्येतावत् अंशः अस्य वर्तते, अथवा पञ्च इत्येतावत् भृतिः अस्य वर्तते। एवं रीत्या सङ्गतिः कर्तव्या। अत्र एवं न शङ्कनीयं। पञ्च इति तु बहुवचने भवति, पुनः अंशः वस्नं भृतिः इति एकवचने कुतः? तद् आहत्य यावत् पञ्च वर्तते तस्य समुदायः विवक्षितः भवति, अतः समीचीनं। ततः अस्मिन् अर्थे प्रथमान्ताद् यथाविहितं प्रत्ययाः स्युः इत्यर्थः। नैव अहं तु अग्रेव गतः, पूर्वमस्ति खलु। सोऽस्यांश इति किम् उक्तवान् अग्रे? इत्यर्थेषु, व्याख्याता कथयति, इत्यर्थेषु प्रथमान्तात् यथाविहितं प्रत्ययः स्युः इत्यर्थः। पञ्चक इति कथयति सङ्ख्याया इति कन् नामाम् सङ्ख्याया अतिर्दन्तायाः कन्, एषु अर्थेषु पञ्चन् इति शब्दात् तत्र सूत्रं पठितं खलु पूर्वं। पञ्चनि शब्दः सङ्ख्यावाचकः शब्दः। अर्थः अत्र वर्तते सूत्रविधानं, प्रत्ययविधायकं सूत्रं तु अस्माभिः पूर्वमेव पठितं। सङ्ख्याया अतिरनन्तायाः कन् इत्यनेन सूत्रेण कन् भवति। पञ्चन् क। ततः पञ्चन् इत्यत्र यः नकारः वर्तते तस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपः भवति। पञ्चक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पञ्चकः इति रूपं सिद्धं भवति। समीचीनं। ततः अस्मिन् सूत्रे एतावानेव विशेषः। इदानीम् अग्रिमं सूत्रमत्र पठामः, तच्च भवति एवं। तदस्य परिमाणम् इति।
तत्र प्रथमं पदं भवति तत्। इदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। अस्य इदम् इत्यस्य शब्दस्य षष्ठीविभक्तेः एकवचने इदं रूपं भवति। परिमाणम् इति प्रथमान्तं। तत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते अधिकाराः अत्र लभ्यन्ते, अनुवर्तन्ते। ततः सूत्रार्थः उच्यते। व्याख्याता कथयति अस्मिन् अर्थे, नाम कस्मिन् अर्थे? तद् अस्य परिमाणम् इत्यस्मिन् अर्थे। प्रथमान्तात् कुतः नाम सूत्रे तदिति प्रथमं पदं प्रथमान्तं वर्तते, अतः प्रथमान्तात् यथा विहितं प्रत्ययाः स्युः। यथा विधानम् अस्मिन् प्रकरणे, आर्हीये प्रकरणे यथा यथा प्रत्ययाः उक्ताः वर्तन्ते तथा तथा भवेयुः इति। समीचीनम्। उदाह्रियते, अर्थः अवगतः, सूत्रार्थश्च अवगतः। उदाहरणं पश्यामः। कथयति प्रास्थिक इति। तत्र प्रस्थं परिमाणम् अस्य, प्रास्थिको राशिः इति। तत्र प्रस्थ इत्यस्मात् शब्दात् यथा विहितः प्रत्ययः ठञ् एव भवति, औत्सर्गिकः। तदेव अग्रे व्याख्याता कथयन् अस्ति। आर्हाद् इत्यत्र परिमाणपर्युदासात् प्राग्वतीयष्ठञ् इति। आर्हाद् ओपुच्छसङ्ख्या, आर्हाद् अगोपुच्छसङ्ख्या परिमाणात् ठक्। अतः ठक् भवितुं नार्हति, यतः प्रस्थशब्दः परिमाणवाचकः इति कृत्वा। परिमाणवाचकाच्च ठकः निषेधः अथवा पर्युदासः कृत एव। कथयति प्राग्वतीयष्ठञ् नाम ठञ् प्रत्यये एव भवति, अतः तदस्य परिमाणम् इत्यनेन ठञ् सति प्रस्थशब्दात् ठञ् आदि इकादेशः आदिवृद्धिः अलोपः प्रास्थ इक प्रास्थिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति प्रास्थिकः इति रूपं सिद्धं भवति। समीचीनम्। अग्रे उच्यते अत्र संख्यापि परिमाणम्। संख्या अपि अत्र परिमाणमेव भवति। पूर्वं तु अस्माभिः उक्तं तत्र अगोपुच्छ आर्हादगोपुच्छसङ्ख्यापरिमाणार्थक इत्यत्र संख्या परिमाणत्वं न भजते इति पूर्वम् उक्तं, परन्तु प्रकृते तदस्य परिमाणम् इत्यत्र संख्या अपि परिमाणमेव भवति इत्यस्ति उच्यमानम्। तत्र केचन विशेषाः सन्ति उच्यमानाः व्याख्यात्रा, ते किञ्चित् श्रोतव्याः, यद्यपि मूलस्थः विषयः तु सम्पन्नः। कथयति अत्र संख्याविपरिमाणं कथयति यद्यपि अगोपुच्छसङ्ख्यापरिमाणात् अर्थात् आर्हादगोपुच्छसङ्ख्यापरिमाणात् ठक् इत्यत्र इति पृथग्ग्रहणात् संख्या न परिमाणं। तत्र संख्या पृथक्तया गृहीता, अतः सा न परिमाणं। कथयति तथाप्यत्र परिच्छेदकत्वात् संख्यायाः परिच्छेदकत्वं वर्तते कृत्वा संख्यापरिमाणं भवति इति। प्रकृते तदस्य परिमाणम् इत्यत्र कथयति उत्तरसूत्रे संख्यायाः परिमाणेन विशेषणालिङ्गात्। अग्रिमं सूत्रं वर्तते किम्? संख्यायाः संज्ञा सङ्घसूत्राध्ययनेषु इति पठिष्यते। तस्मिन् सूत्रे संख्यायाः परिमाणेन विशेषणत्वं स्वीकृतं वर्तते। अतः तल्लिङ्गात् तज्ज्ञापकात् प्रकृते अपि तदस्य परिमाणम् इत्यत्रापि संख्यावाचकशब्दः यदि कोऽपि सोऽपि परिमाणवाचकः ग्राह्यः। कथयति तेन षष्टिः परिमाणमस्य षाष्टिकमिति सिद्धम्। एवं खलु षाष्टिकमित्यादीनि रूपाणि अपि सिद्ध्यन्ति
प्रस्थं परिमाणम् अस्य प्रास्थिकराशिः इति यथा, प्रास्थिको राशिः इति यथा तथा। कथयति द्विषष्ट्यादिभ्यः तु अनभिधानान्नेति भाष्ये स्पष्टम् इति। नाम द्विषष्ट्यादिशब्देभ्यस्तु तत्र अनभिधानं अभिधानं नास्ति, ततः प्रयोगाः न सन्ति इति कृत्वा तदस्य परिमाणम् इत्यस्मिन् अर्थे तत्र औत्सर्गिकः ठञ् न भवति। अतः द्वैषाष्टिकम् अथवा द्वैषष्टिकम् इत्यादीनि रूपाणि न भवन्ति, अभिधानं न भवति इति कृत्वा। तर्हि किम् आयातम् एतावता? सङ्ख्यायाः परिमाणत्वं सर्वथा न भवति इति न, प्रकृतस्थले भवति, अन्यत्र न भवति। तदस्य परिमाणम् इत्यत्र सङ्ख्यापि परिमाणत्वेन स्वीक्रियते। सङ्ख्यायाः संज्ञा सङ्घसूत्राध्ययनेषु इत्यत्र तत्र सङ्ख्यायाः परिमाणेन विशेषणाल्लिङ्गात्। अध्यर्थपूर्व इत्यत्र तु उक्तरीत्या एव सङ्ख्याशब्दः परिमाणकोटो नान्तर्भवति इति भेदः अवगन्तव्यः। तत्सर्वमपि इदं सिद्धान्तप्रतिपादनं लक्ष्यानुरोधमेव। समीचीनं। यद्यपि मूले अयं विषयः न उक्तः, व्याख्यात्र किञ्चित् उक्तः, अग्रे प्रयोजनं भविष्यति अग्रिमेषु सूत्रेषु। भवतु। इदानीम् अग्रिमं सूत्रं वयं प्रविशामः। अग्रिमं सूत्रं भवति सङ्ख्यायाः संज्ञा सङ्घसूत्राध्ययनेषु इति। सूत्रस्य पदच्छेदः ज्ञेयः। तत्र सङ्ख्यायाः इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं रूपं भवति आकारान्तस्य सङ्ख्या इति शब्दस्य। ततः संज्ञासङ्घसूत्राध्ययनेषु इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः बहुवचनान्तं भवति। समीचीनं। ततः अत्र विग्रहः ज्ञेयः। संज्ञा च सङ्घश्च सूत्रञ्च अध्ययनञ्च संज्ञासङ्घसूत्राध्ययनानि तेषु संज्ञासङ्घसूत्राध्ययनेषु इतरेतरयोगद्वन्द्वसमासः प्रकृते वर्तते। अनुवृत्तिं पश्यामः। मूले कथयति ग्रन्थकारः पूर्वसूत्रमनुवर्तते, अर्थात् प्रकृते तदस्य परिमाणम् इत्यनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात्वा इति अन्येपि अधिकाराः यथा पूर्वम् अत्र लभ्यन्ते। अग्रे कथयति तथा च तदस्य परिमाणमित्यर्थे प्रथमान्तात् सङ्ख्यात्मकपरिमाणवाचिनः सूत्रार्थं कथयन्नस्ति। एवं खलु, तदस्य परिमाणमित्यस्मिन् अर्थे प्रथमान्तात् सङ्ख्यापरिमाणवाचिनः। अधुना ज्ञायते खलु कथं सङ्ख्यायाः अपि परिमाणत्वमत्र विवक्षितं वर्तते। तदस्य परिमाणम् इत्यत्र अत्र लभ्यते खलु, तत्र परिमाणस्य विशेषणत्वेन सङ्ख्या उपतिष्ठते। एवं खलु एवं तर्हि तत्र उच्यते सङ्ख्यात्मकपरिमाणवाचिनः यथाविहितं प्रत्ययाः स्युः इत्यर्थः। यथाविहितं प्रत्ययाः भवन्ति इति। समीचीनम् इति सूत्रस्य अर्थः। उदाहरणमग्रे साधयिष्यते, परन्तु ततः पूर्वम् अत्र वार्तिकमेकम् उच्यमानं वर्तते। वार्तिकमस्ति एवं, कथमिति चेत्
संज्ञायां स्वार्थे प्रत्ययो वाच्यः इति। संज्ञायां गम्यमानायां तु प्रकृते स्वार्थे प्रत्ययः वक्तव्यः इति। नाम परिमाणार्थे सति स्वार्थः तत्र गम्यमानः भवति इति प्रायः। अस्तु, पश्यामः किं कथयति। तत्र वार्तिकस्य अर्थं चिन्तयामः। तत्र संज्ञाविषयः यदि विवक्षितः भवति अथवा गम्यमानो भवति तर्हि प्रकृतसूत्रेण यः प्रत्ययः विधीयते सः प्रत्ययः स्वार्थे भवति इति। खलु तत्र अग्रे पञ्चकाः शकुनयः इत्यादीनि उदाहरणानि साधयिष्यन्ते। अतः तत्र नाम तत्र तत् परिमाणम् येषाम् इत्यादेः अर्थस्य तत्र सामर्थ्यं नास्ति, योग्यता नास्ति। अतः स्वार्थे एव तत्र प्रत्ययः एषः वक्तव्यः इति उदाहरणानां सिद्धिवेलायाम् अस्माकं विषयः स्पष्टः भविष्यति। व्याख्याता तदेव कथयन्नस्ति, पश्यन्तु। पञ्चकाः शकुनयः इत्यत्र पञ्चपरिमाणम् येषाम् इत्यर्थो न सम्भवति, नाम सः अर्थः एव नात्र सम्भवति। पञ्चकाः शकुनयः नाम पञ्चसङ्ख्याकाः शकुनयः, शकुनैर्नाम पक्षिः, एवं खलु उक्तवान्। परिमाणम् येषाम् इत्यर्थो न सम्भवति, कथयति आदशतः सङ्ख्याः सङ्ख्येये, एवं खलु। नाम दश एक इत्यस्मात् आरभ्य दशन् इति शब्दः सङ्ख्यातः पूर्वं सङ्ख्याः सङ्ख्येये भवन्ति, एवं किल। इति पञ्चन शब्दस्य सङ्ख्येयवृत्तित्वेन पञ्चनशब्दः सङ्ख्येयवृत्तौ एव भवति। सङ्ख्यया यस्य पदार्थस्य द्रव्यस्य वा परिगणनं क्रियते सः सङ्ख्येयः भवति। यथा एकः वृक्षः, द्वौ वृक्षौ, चत्वारः वृक्षाः, पञ्चवृक्षाः इत्येवं रीत्या। पञ्चवृक्षाः इत्यत्र पञ्च इति सङ्ख्याशब्दः, वृक्षाः सङ्ख्येयाः वर्तन्ते, अतः पञ्चन इति सङ्ख्या तत्र सङ्ख्येयार्थे प्रयुक्ता इति भावः भवति। सम्यक् तदेव कथयति आदशतः सङ्ख्याः सङ्ख्येये इति पञ्चनशब्दस्य सङ्ख्येयवृत्तित्वेन पञ्चपरिमाणम् इति सामानाधिकरण्य अनुपपत्तेः। नाम सा सङ्ख्या पञ्चन इति सङ्ख्या सङ्ख्येयार्थे प्रयुज्यते, पञ्चन इति सङ्ख्या सङ्ख्येयार्थे प्रयुज्यते इति कृत्वा पञ्चपरिमाणम् इति एतादृशे अर्थे तत्र सामानाधिकरण्यत्वं न भवति, एकार्थवृत्तित्वं सामानाधिकरण्यम्। अर्थः भिन्नः भवति, सङ्ख्यायाः अर्थः च भिन्नः भवति, स न परिमाणार्थः। अतः संज्ञायां गम्यमानायां तु स्वार्थे एव प्रत्ययः वक्तव्यः इति भावः। अतएव कथयति अग्रे, अतः संज्ञायां स्वार्थे एव सङ्ख्यायाः प्रत्ययः इति पर्यवस्यति इति भावः इति। सम्यक् इति वार्तिकस्य अर्थः। तत्र कश्चन विचारः इतोपि उक्तः, यद्वा इति पश्यन्तु, अर्थात् अथवा। पश्यन्तु किमुक्तं मूले, द्व्येकयोः इतिवत् सङ्ख्यामात्रवृत्तेः परिमाणिनि प्रत्ययः इति। अयं विचारः भवन्तः स्मरेयुः अस्माभिः शब्दाधिकारप्रकरणे, अजन्तपुल्लिङ्गप्रकरणे द्व्येकयोर्द्विवचनैकवचने इति सूत्रपठनवेलायां विचारितः आसीत्, भवन्तः स्मरेयुः। अतीव सूक्ष्मतया व्याख्यायामपि तत्र स्मृतः कृतः अयं विचारः, अत्र तु स्मर्यमाणः वर्तते, एवं खलु। अत्र नाम वार्तिकद्वारा यदुच्यमानं वर्तते तथापि पञ्चकाः इति प्रयोगः साधनीयः। अथवा परिमाणार्थे अपि यत्र प्रत्ययः साधनीयः तत्र भिन्ना युक्तिः आश्रियमाणा वर्तते। सा युक्तिः, तां युक्तिं प्रति सूत्रकारस्य एव
प्रामाण्यं प्रदर्श्यमानं वर्तते तस्याः युक्तेः दाने। कथयति यद्वेति अग्रे पश्यन्तु। तत्र मूलपङ्क्तिः पठिता खलु, किं द्वेकयोः इतिवत् सङ्ख्यामात्रवृत्तेः। द्वेकयोः इत्यत्र सङ्ख्यायां सङ्ख्या वर्तते, द्वि अपि च एक इति। सङ्ख्येये नास्ति, यद्यपि सङ्ख्येये भवति, परन्तु सूत्रकारेण सङ्ख्यायामपि तत्र द्वि अपि च एक इत्यनयोः प्रवर्तना कृता वर्तते, प्रयोगः कृतः वर्तते। अतः तथा सङ्ख्यामात्रवृत्तेः परिमाणिनि, नाम सङ्ख्यामात्रवृत्तौ गम्यमानायां प्रकृतपञ्चनशब्दात् परिमाणिनि अपि प्रत्ययः भवितुमर्हति उच्यते। अयञ्च विचारः तदैव अवगन्तुं शक्यः यदि तदेव द्वैकयोर्द्विवचनैकवचने इत्यत्र अस्माभिः यः विचारः कृतः आसीत् व्याख्यानादाय प्रयोगसङ्गतिविषये, अपि च सङ्ख्याः सङ्ख्येये भवन्ति, सङ्ख्याः सङ्ख्यार्थे भवन्ति, को नाम सङ्ख्येयः, कः नाम सङ्ख्यार्थः इत्यादिविषयः अपि अस्माकं स्पष्टः स्यात्। सः अपि सर्वोऽपि विषयः अस्माभिः द्वैकयोर्द्विवचनैकवचने इति सूत्रप्रतिपादनवेलायां विस्तरेण उक्तः आसीत्। भवतु। आम्, तर्हि यद्वा इत्यतः या पङ्क्तिः मूले उक्ता तां पङ्क्तिमादाय व्याख्याता अग्रे कथयन्नस्ति। पश्यन्तु। द्विशब्दस्य एकशब्दस्य च सङ्ख्येयवृत्तित्वेऽपि, सङ्ख्येये एतत् शब्दद्वयमपि, एतत् सङ्ख्याशब्दद्वयमपि, सङ्ख्येयवृत्तित्वे अपि द्वेकयोः इति समासवृत्तौ, द्वेकयोर्द्विवचनैकवचने इति समासवृत्तौ एकत्वद्वित्वपरत्वम् अभ्युपगम्यते। नाम समासे एकत्वं द्वित्वं च अभ्युपगम्यते। अन्यथा द्वेकयोः इति द्विवचनानुपपत्तेः, तर्हि द्विवचनमेव कथं स्यात्? यदि सङ्ख्येये एव तयोः स्वीकारः स्यात् तर्हि द्वेकयोः इति द्विवचनस्य उपपत्तिरेव न स्यात्, सिद्धिरेव न स्यात्। एकशब्दस्तु नित्य एकवचनान्तः खलु, अतः। अपि च सङ्ख्यार्थे भवति सः शब्दः। अयं विचारोऽपि तत्र विचारितः आसीत्। सम्यक्। कथयति तद्वत् पञ्चकाः शकुनयः इति तद्धितवृत्तावपि पञ्चनशब्दस्य, पञ्चकाः शकुनयः इति तद्धितवृत्तिः वर्तते खलु अत्र। पञ्चनशब्दस्य पञ्चत्वसङ्ख्यापरतया, नाम पञ्चत्वसङ्ख्या वर्तते, नाम सङ्ख्यात्वे सङ्ख्यार्थे अत्र सङ्ख्या स्वीक्रियमाणा वर्तते इति सङ्ख्यापरतया पञ्चत्वं परिमाणम् अस्य इति सामानाधिकरण्यं स्वीकृत्य तदा सामानाधिकरण्यं लभ्यते। पञ्चत्वं परिमाणम् अस्य सामानाधिकरण्यं स्वीकृत्य पञ्चत्ववाचिनः पञ्चनशब्दात्, तर्हि पञ्चत्ववाचिनः शब्दः सम्पद्यते यदा प्रकृते सङ्ख्यार्थे पञ्चनसङ्ख्या स्वीक्रियते, न तु सङ्ख्येये शब्दात् पञ्चत्वरूपपरिमाणवति प्रत्ययः उपपद्यते इत्यर्थः। तर्हि पञ्चत्वरूपपरिमाणवान् यः वर्तते तस्मिन् अर्थे प्रत्ययस्य उत्पत्तिः जायते इति अर्थः अत्र अवगन्तव्यः। सम्यक्। नूनमेव भवन्तः एताः पङ्क्तिः अवगन्तुं शक्नुवन्ति यदि द्वेकयोर्द्विवचनैकवचने इत्यत्र गत्वा विचारः कृतः वर्तते। तर्हि कथयति तत्र संज्ञायां स्वार्थे उदाहरति इति। संज्ञायां गम्यमानायां स्वार्थे नाम वार्तिकस्य वचनम् अङ्गीकृत्य उदाहरति। किं मूले पश्यन्तु। पञ्चैव पञ्चकाः शकुनयः, स्वार्थे पञ्च एव पञ्चकाः, के शकुनयः पक्षिणः। एवं खलु। अग्रे परिमाणिनि अर्थे अपि उदाहरिष्यते। तस्मिन् अर्थे उदाहरणं तु समानमेव, अर्थभेदेन उदाहरणम् अन्यञ्च विशेषम् एतत् सूत्रगतं वयम् अग्रिमपाठे द्रक्ष्यामः। अद्य तावत् अत्रैव अयं पाठः उपसंह्रियते।
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु ठञधिकारे अवान्तरप्रकरणस्यास्य आर्हीयप्रकरणस्य 11 पाठः अस्माकं क्रमे सम्पन्नः। नमः सर्वेभ्यः श्रोतृभ्यः।